नमस्कार इन्दु श्रीयन्त्रोद्धारकप्राणदेवरस्तोत्र केळोण बन्नि नमामिदूतं रामस्य सुखदं चसुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिवारणं नानारत्नसमायुक्तं कुण्डलादिविराजितं सर्वदाभीष्टधातारं सतां वैदृढमावहे वासिनं चक्रतीर्थस्य दक्षिणस्तगिरौ सदा तुङ्गाम्भोदितरङ्गस्य वातेन ना परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं रूपोत्तमैः धूपदीपादिनैवेद्यै दी पञ्चकाद्यै च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभम् व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः पटे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते बीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रान् यशार्थी लभते यशः विद्यार्थिलभते विद्यां धनार्ति लभते धनम् सर्वता मास्तु सन्देहो हरिः साक्षिजगत्पतिः यः करोत्यर्थसन्देहं सयाति नरकं ध्रुवम् इति श्रीयन्त्रोद्धारक प्राणदेवरस्तोत्र सम्पूर्णं श्रीकृष्णार्पणमस्तु